दमिद्भिदे रक्षिता प्रायो ददः स्वस्ताये स्वस्ति न इन्द्रो वृद्धसभाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिचो अरिष्टनेमिः स्वस्ति नो बृहस्पति ददातु पृषदस्वामरुतः पृश्चिन्नाथः शुभं यवानो विदथेषु जग्मयः अग्निजीवा मनवः सूरचक्षो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरे रंगे स्तुष्टुवागुं सस्तुनोभिर्होसेमहि देवहितं यदायुः शतमिन्नो शरदो हन्ति देवा यत्रा नक्षत्रा जरसं तन्नो नाम पुत्रासो यत्र पितरो भक्ष्यतार्यगन्तो रदितिरन्तरिक्षं रदिति माता स पिता स पुत्र विश्वे देवा अदितिः पञ्च जना अदिति जातमदिति जनितं शान्ति अन्तरिक्षगुं